गुरुदेव महेश्वरः साक्षात् परं ब्रह्म तस्मै श्री गुरवे अरुण किरण जाले रंजिता सावकाशा विदित जप बटिका पुस्तिका भीतिहस्ता इतर कर बराढ़ा परिबाला नित्य कल्याण। मान्यः यागस्थ राष्ट्रीय संस्कृत संस्थानस्य श्रीमद् गंगानाथझा परिसरस्य निदेशकाः अतीव कर्मठाः विद्वांसः प्रयत्नशीलाः मनीषिणः आचार्याः प्रोफेसर ललित कुमार त्रिपाठी वर्याः पाणिनि संस्कृत विश्वविद्यालयस्य अभिनवाः कुलपतयः श्रीमन्तः अत्यन्तम् उदारचेतसः मेनन महाभागाः जगन्नाथ विश्वविद्यालयस्य आचार्याः पाठी महोदयाः संचालकाः जना भगिन्यः अथ च त्रिपाठीवर्याः इदानीं स्वागतं कृतवन्तः जनार्दन महोदयाः अन्ये च समवेताः आचार्याः अद्य आत्मनः प्रचेलिमं भागधेयं मत्वा शास्त्र चर्चायै अहं प्रवृत्तः। यद्यपि ईदृशेषु विषयेषु अस्माकं प्राक्तन आचार्याः एव प्रमाणं भवन्ति, अस्माकं तादृशी गतिः नास्ति, सत्यं ब्रवीमि। तथापि पूज्य पादानां पंडित श्री रामप्रसाद त्रिपाठी गुरुवर्याणां श्री राममित्र शुक्ल गुरुवर्याणां किमपि उपजीव्यम् आसाद्य इह वक्तुमहं प्रवर्ते। तत्र इदं प्रसिद्धं व्याकरणमपि दर्शनं भवति। यथा प्रस्थानान्तरे मोक्ष पदार्थः अत्रापि मोक्ष पदार्थः अत्रापि अंतःकरण शुद्धोपायाः अत्रापि साधना पंथानाः साधना पथाः एवञ्च यथा विभिन्नेषु प्रस्थानेषु परमात्म तत्व दर्शनस्य यतः दर्शनस्य व्युत्पत्तिः प्रसिद्धा दृश्यते परमात्म तत्त्वमेन तदेव दर्शनम्। अतः अत्रापि शब्द साक्षात्कारः वैयाकरणानां मते शब्द ब्रह्मवादिनां मते प्रसिद्धेव। अतः शब्द ब्रह्मणः साक्षात्कारस्य सत्त्वात् अस्यापि दर्शनत्वम् अक्षुण्णमेव। अन्यदपि कारण जातं, तथापि मोक्षे प्रवणत्वात् अस्य शास्त्रस्य दर्शनत्वम् अबाधितम् इत्यहं संक्षेपतः प्रतिजाने। तत्र भागवदीये यद्यपि काशिका कृता अकालिकं व्याकरणम् इति प्रोक्तम्, अर्थात अस्मिन् पाणिनीये व्याकरणे कालस्य लक्षणं नास्ति इति प्रोक्तम्। तेषामिदं तात्पर्यं भवेत् यत् पाणिनिना साक्षात् कालस्य लक्षणं न कृतम्। कालशब्दस्य कालः बहुधा कालः परिमाणिना इत्यादिना
अन्यत्र तत्रापि बहुत्रापि कालशब्दस्य प्रयोगः कृतः परन्तु लक्षणं न विहितम् अतः अकालिकं व्याकरणम् इत्येव तस्य विवरणमपि तत् साक्षात् दत्तम्। परन्तु भर्तृहरिणा किंवा भगवान् भाष्यकारः कालस्य लक्षणं स्पष्टं करोति। तत्र या आधारशिला स्थापिता आचार्येण भर्तृहरिणा तदाधारमेव वयं प्रवर्तामहे। अध्याहित कलामस्य कालशक्तिमुपासिताः जन्मादयो विकारा षट् भावभेदस्य योनयः। इयं कालशक्तिः तावत् तस्याः लक्षणं किम्? अध्याहित कलामस्य तत्र कालः परिमाणिनः इत्यस्मिन् सूत्रे येन मूर्तीनाम् उपचयाश्च लक्ष्यन्ते स कालः। साक्षात् एभिर्वचोभिः कालस्य लक्षणं प्रस्थापितं भगवता भाष्यकृता। तत्र कैयटेन श्रीमता नागेशेन च येन इत्यस्य एकवचनत्वम् आश्रित्य अवलम्ब्य स्पष्टम् उक्तं येन इत्यनेन एकवचनेन एवं प्रतिभाति एवं प्रतीयते कालः एक एव। तथैव अत्रापि कालः एक एव। अतएव भर्तृहरिणा स्वकीय कारिकायाम् अध्याहित कलामस्य कालशक्तिमुपासिताः इत्यत्र अध्याहित पदं पन्यस्तम्। अध्याहिताः अध्यस्ताः आरोपिताः कलाः भेदाः यस्यां सा अध्याहित कला। अर्थात् साक्षात् काले भेदाः न सन्ति। क्षण लव निमेषादयः यावन्तः भेदाः प्रतीयन्ते व्यवहारे उपयोगे च ते भेदाः सर्वथा अध्यस्थाः क्रियामाध्यमेनैव प्रवर्तमानाः अवलोक्यन्ते। वस्तुस्तु साक्षात् काले भेदाः कालस्य भेदाः वा न वर्तन्ते। अतएव अध्याहित कलाम्यस्य अध्याहिताः अध्यस्ताः आरोपिताः इत्यादि तत्त्वव्युत्पत्तयः अपि प्रवर्तन्ते। तत्र भवन्तः विचारं कुर्वन्तु। यत्र अस्य जगतः विवर्तानन्तरं यतः प्रथमा कारिका यतः तत्र जगतः प्रक्रिया ब्रह्म विवर्तते। यतः जगतः प्रक्रिया तत्र समग्रां कारिकां न वदामि अनादिनिधनम् इत्यादि। तत्र विवर्तते इत्यस्याः क्रियायाः कर्ता ब्रह्मपदं ब्रह्मेति। तदनन्तरं तस्य प्रभावः किं भवति? यतः जगतः प्रक्रिया इति तस्य फलं विवर्त इत्यस्य फलं जगतः प्रक्रिया इति जायते। जगतः प्रक्रिया कीदृशी? जन्माद्यस्य इत्यादिना जगतः प्रक्रिया उलक्ष्यते। जगत् जायते, जगत् सुस्थिरं भवति, जगत् प्रलुप्तं भवति, प्रबलीयते। एवं उत्पत्ति स्थित विलय भेदैः तत्र जगतः प्रक्रियायाः निरूपणं कृतम्। एवं प्रकारेण तत्र कालाख्याशक्तिः कथं माहात्म्यं स्वकीयं माहात्म्यम् उधत्ते इत्यपि विचारः करणीयः एव। तत् येन उक्तं येन मूर्तीनाम् उपचयाश्च लक्ष्यन्ते स कालः। उपचयः वर्धनम्, अपचयः क्षयः। अतएव तत्र जायते, अस्ति, विपरिणमते, वर्धते, ह्रस्यति, नश्यति इत्यादिना
पदार्थानां यावन्तः पदार्थाः वर्तन्ते तेषां केचन भावविकाराः परिलक्षिताः। स च कालः यद्यपि एकेव भाष्यस्य इमाः पङ्क्तयः वर्तन्ते, स च आदित्यगत्या तादात्म्यम् आपाद्य कालः आदित्यगत्या इतः कालक्रिययोः अस्ति कश्चित् सम्बन्धः, लक्षणः सम्बन्धः। केचन आचार्याः एवमेव वदन्ति यत् क्रिया व्यतिरिक्तः कालः न प्राप्यते, क्रिया एव कालः। आचार्यस्य नागेशस्य मतम् एवं मञ्जूषायां प्रतिपादितं। तथापि अत्र कालप्रमुखेन वयं विचारं कुर्मः, अतः कालाक्कसत्ताम् अवश्यमेव अवधारयामः। तत्र कालाख्यासक्ति भावं जनयति। यद्यपि जायते इत्यस्य जननक्रियायामपि कालः कारणमेव, तत् समवेतैः अन्यैः वासना प्रमुखैः अन्यैरपि कारणैः भवितव्यम्। अन्यदेतत् परन्तु उपचयापचयावधारणे कालस्य प्रामुख्यं वर्तते एव। अतः जायते, ह्रस्यते, जायते, पुनः किं सर्वेषामयं सिद्धान्तः उत्पन्नं द्रव्यं क्षणं निर्गुणं निष्क्रियं तिष्ठति, अतः अस्ति। जायते इत्याकारिकापि क्रिया, अस्ति इत्याकारिकापि क्रिया, अयमपि भावविकारः। तथा अत्रापि कालस्य सूक्ष्मतः सन्निवेशः अस्त्येव। कालसम्बन्धमन्तरा क्रियायाः प्रवृत्तिर्नास्ति, तथा जायते इत्यस्य व्यवहारस्य संभवत्वात् एवं अस्ति इत्यस्यापि अवस्थानस्यापि क्रियारूपत्वेनैव व्यवहारस्य सत्त्वात् क्रिया एव तत्र महोदय भवान् म्यूट् अभवत्। आचार्याः आचार्याः भवतां ध्वनिः न आगच्छति। आगच्छति न वा? इदानीम् आगतम्, इदानीम् आगतम्। बहुकालात् नागच्छति। इदानीमेव केवलं किमपि तत्र जातमस्ति। तथा एवं प्रकारेण जायते, अस्ति, विपरिणमते। अहम् एवमर्थं ब्रवीमि, तत्र शब्दब्रह्मणः अन्यच्च किमपि तत् एते भावविकाराः भवन्ति। केचन वदन्ति इयं कालाख्याशक्तिः परतन्त्रा, केचन वदन्ति इयं कालाख्याशक्तिः स्वतन्त्रा। यतः आचार्येण सोपकृतैव एतत् स्पष्टं उल्लिखितं वर्तते यत् कालाख्येन स्वातन्त्र्येण अन्याः सर्वाः परतन्त्राः शक्तयः वर्तन्ते। अतः या कालाख्याशक्तिः सा सर्वथा स्वतन्त्रा शक्तिरस्ति। तदधीनमेव अन्याः कालाख्येन स्वातन्त्र्येण सर्वाः परतन्त्राः जन्मवत्याः शक्तयः समाविष्टाः कालशक्तिवृत्तिम् अनुपतन्ति। परन्तु एतद् वाक्येन इदं नावधेयम् इयं कालाख्याशक्ति सर्वथा स्वतन्त्रा। इयमपि मायांगभूता शक्ति, अविद्यांगभूता शक्ति। अतः स्वातन्त्र्यं सर्वथा सापेक्षम् अस्ति। जन्मवत्याः याः समाविष्टाः शक्तयः सन्ति, तासाम् अपेक्षया अस्याः शक्तेः स्वातन्त्र्यं
परंतु या अविद्या शक्तिरस्ति यथा माया शक्तिरस्ति प्रघट्टके तत्सर्वं लिखितं तस्य अंतर्भूतत्वात् इयमपि कालक्रमणः तंत्रं भजते कारणं तत्र व्यवहारे पश्चात् पुराणे स्वप्यस्य अनुवर्तनम् अवलोक्यताम् यथा सनकादीनां कृते कश्चित् व्यवहारः उपलभ्यते यत् पंचायन वर्षाभाः पूर्वेषामपि पूर्वजाः तेषां पंचहायनमेव कालः भवति परन्तु ते अवस्थातः पूर्वेषामपि पूर्वजाः भवन्ति किं कारणं पश्यन्तु तावत् अस्माभिरपि एवं कर्तुं शक्यते चेत् तर्हि शोभनं ते भगवतः श्रीरामचन्द्रस्य अवस्था अस्मद्दृष्ट्या 10 सहस्रवर्षीया वर्ष यावत् पर्यन्तम् आसीत् परन्तु वस्तुतः शरीरदृष्ट्या पदार्थदृष्ट्या कालाख्यशक्तिदृष्ट्या ते 15 वर्षीयाः यावत् आयुः आसन् वाल्मीकिमत प्रमाणं कारणमस्ति किं जायते भवतु अस्ति भवतु विपरिणामः तावत् भवतु विपरिणमितेऽपि काले विपरिणामेऽपि या शब्दशक्तयः वर्तन्ते या मन्त्रशक्तयः वर्तन्ते या साधनाशक्तयः वर्तन्ते तासां बलेन अस्याः कालशक्तेः नियन्त्रणं भवति अतएव ते लोकव्यवहारतः पूर्वेषां पूर्वजाः इति व्यवहारेण सभाजयन्तोपि वस्तुतः पदार्थगत आयुषा ते 5 वर्षीयाः एव आसन् भगवान् रामचन्द्रः 15 वर्षीयः एव आसीत् एतत् वाल्मीकि अत्यन्तं विस्तरेण सविस्तरं प्रतिपादितमस्ति अतः एतत् न मन्तव्यम् इयं कालशक्ति सर्वथा स्वतन्त्रा शक्तिरस्ति अस्याः कालशक्तेः सापेक्षतया स्वातन्त्र्यम् अन्य सापेक्षतया पारतन्त्र्यम् उपस्ति अतः इयं कालशक्ति सर्वथैव स्वतन्त्रा नास्ति अतएव तद् उल्लिखितं कालाख्येन स्वातन्त्र्येन इत्यस्याः व्याख्यानं यदि ग्रन्थम् अवलोक्य कुर्मः प्रतिपादयामः तदा अस्य स्वातन्त्र्यं सापेक्षमेव भवति एवं प्रकारेण संसारे यत् वैश्वरूपं दृश्यते अस्माकं सिद्धान्ते एकः शब्दः सर्वशब्दः एकः शब्दः विश्वशब्दः सिद्धान्तकौमुद्यां तत् प्रतिपादितं वर्तते उभौ अपि सर्वपर्यायौ परन्तु मूलतः एतत् नास्ति यदा समष्ट्यभिप्रायेण वयं प्रयोगं कुर्मः तदा सर्वशब्दस्य प्रयोगः यथा उद्भूतावयवभेदविवक्षया सर्वशब्दस्य समुदायस्य प्रयोगं कुर्मः तदा विश्वशब्दस्य प्रयोगः अम्बाकर्तृकृता एतत् सर्वमेव सविस्तरं निरूपितम् अतएव यावत् वैश्वरूपता भिन्नरूपता उद्भूतावयवभेदविवक्षता यत् प्रतिपदार्थस्य भेदः यत् प्रतीयते तत् सर्वत्रापि कालशक्तेरेव नियामकत्वं कालशक्तेरेव कारणत्वेन तत् अभिमता वर्तते एवञ्च तत्र अस्याः यद्यपि निरूपणं स्वतन्त्र एव कालाख्ये कालसमुद्देशे अस्ति तथापि अत्र संक्षेपतः एव वयं विषयम् अवधारयामः अत्र प्रतिबन्धकतया अभ्युपज्ञात्मकतया अस्याः कालशक्तेः संचारः जगत्यवलोक्यते कांश्चित् भावान् प्रतिबध्नाति कांश्चित् भावान् अभ्युपज्ञया कार्येषु प्रवर्तयति स्पष्टमेव पिकादीनाम् उदाहरणं पिकानां सत्ता सर्वथैव भवति तथापि ते वसन्तकाले एव
स्वकीयं शब्दं समुदीरयन्ति। तथापि एतत्तु लौकिकम्। अस्मत् विचारेण यथा एकं वाक्यं स्मरामि, अद्यत्वे तु पाणिनीयमेव। इदं वाक्यं कालशक्तेः सञ्चारमन्तरा व्याख्यातुं न शक्यते। यतः शब्दानुशासनस्य साधुत्वावधारकस्य शास्त्रस्य नियामकबलं यदस्ति तत् इदानीम् अद्यत्वे पाणिनीयस्यैव। स्पष्टं वर्तते कालाख्याशक्ति अन्यानि शास्त्राणि इदानीं प्रतिबध्नाति। पाणिनीयशास्त्रस्य कृते अभ्युनुज्ञां प्रसूते। अतः अद्यत्वे पाणिनीयमेव इत्यादि व्यवहाराः भवन्ति। अवलोकयन्तु, बहुधा स्तोत्राणि सन्ति, बहुधा वेदे मंत्राः वर्तन्ते। तेषाम् उच्चारणं, तेषां पाठः यदि अस्मिन् काले क्रियते तदा फलाय भवति, परन्तु यदा तादृशे काले न युज्यते, तेषां प्रयोगः न क्रियते, तदा संध्या बन्ध्या भवति, निष्फलं भवति इत्यादि तत्र फलानि प्रतिश्रुतानि। तत्र किं कारणं? कालेव तत्र व्यवस्थापकत्वेन अवतिष्ठते। अतः तत्र कालस्य माहात्म्यं प्रतिबंधकत्वेन अभ्युनुज्ञादातृत्वेनापि कर्तव्यम्। एवञ्च जगतः अस्य नियामकत्वं नियन्त्रकत्वम् अपि कालस्य वर्तते। तदपेक्षया अस्याः कालाख्याशक्तेः स्वातन्त्र्यं भवत्येव। अतएव उचित उक्तं ततस्य प्रतिभावं वैश्वरूपस्य प्रतिबन्धाभ्यनुज्ञाभ्यां शक्तिवच्छेदकत्वेन क्रमवान इव आभासोपगमः लक्ष्यते। यद्यपि अस्य क्रमः नास्ति, कालः कश्चित् क्रमवान् नास्ति, तथापि आदित्यक्रियया तादात्म्यम् आपाद्य क्रियासु क्रिया सर्वथा एव अनुमेया भवति। क्रिया सर्वथा एव अनुमेया भवति। इत भाष्यम् अत्र परोक्षलिट् सूक्तस्य भाष्यं प्रमाणमेव अत्र क्रियाचराम् अत्यन्तम् अदृष्टा इत्यादि कृता। अनुमानप्रकारः आकलनमेवं कर्तुं शक्यते। यथा घटगणने यावती सामग्री अपेक्षिता, कुलालः, चीवरं, दण्डादिकं, मृदादिकं, जलादिकं सर्वापि सामग्री तत्र उपस्थिता वर्तते, तथापि कार्यं न भवति। सत्यां सामग्र्यां समोधानां सामग्र्यां कार्यस्य उत्पत्तिः स्यात्, तथापि सत्यामपि सामग्र्यां यदि कार्यं नोत्पद्यते, तदनन्तरं किञ्चित् हस्तादिकं चालयति, तदा तदनन्तरमेव क्रियायाः फलस्य प्रसूतिर्भवति। अतः सामग्री समवधान मध्ये, फलस्य प्रसूति मध्ये, सामग्री समवधान फल प्रसूति मध्ये यावान् यः कालः व्यवहितो भवति, तत्रैव काले वयम् अनुमानं कुर्मः क्रियायाः सत्ताम्। अतः तस्मिन्नेव काले क्रिया भवति, अन्यथा सत्यामपि सामग्र्यां किमपि फलं नोत्पद्यते, किमपि कार्यं नोत्पद्यते। अतः सामग्री किञ्च फलोत्पत्त्य मध्ये एव तस्याः क्रियायाः तत्र वयम् अनुमानं कुर्मः, सत्तां कुर्मः। एवञ्च प्रकारेण आदित्यगत्या, आदित्यः सर्वत्रैव चलति, सर्वत्रैव सममेति, तद्गत्यैव असौ कालः तादात्म्यभावमापन्य क्षणलवनिमेषादिभिः बहुधा उपचर्यते। वस्तुस्तु यदा योगिनां साधनया शब्दाभ्यास जनित विलक्षण प्रभावेन च तत् क्रियया सह यत् तादात्म्यभावः कालस्य प्रदत्तः, तेन सह यदि ते मंत्रबलेन साधनाबलेन तस्याः पार्थक्यं जनयन्ति, तदा
तेषु कालः एव काले संचरणे साक्षात् व्यवस्था नास्ति, स्वयमेव न कालः चलति, अपि तु क्रियया सन्निधानात् तस्य गतिर्भवति। अतः तद्गत क्रिया रहिताः तत् कालस्य प्रभावं नोपपादयन्ति। एतदस्माभिः प्रागेव प्रतिपादितं वर्तते। तत्र अत्र अध्यास प्रकरणे स्वप्न विज्ञान पुरुषवत् बहिस्तत्त्वाः रसपन विलक्षणाः भोक्ति भोक्तव्य भोग्यन्थयः विवर्तन्ते इत्यादि कृत्वा अस्य विवरणं दत्तं। यथा स्वप्ने कश्चित् जनः रोदिति खादति पिबति अनेकाम् अवस्थां प्राप्नोति, परन्तु वस्तुगत्या जागरिते सति तस्य तथा भावः नोपलभ्यते। एवं प्रकारेण अध्यासेनैव एतत् सर्वम् उपजनितं भवति। एवं अतएव अयमेव कालः क्रियायाम् आपद्य तत्र मम क्रियाभिः तत्र अवस्थानात् क्रियासु अवस्थानात् मम अहंकार इत्यादि ग्रन्थीनामपि अयं कालः जनको भवति। तथापि तत्र वस्तुतः न भवति, अध्यास विधिनैव तस्य जनकत्वं परिकल्पनीयं भवति। अयं च कालः वेदे पुराणेष्वपि स्मृतिष्वपि बहुधा परिहितो भवति। अस्य कालस्य विषये तृतीय कांडे एका कारिका उपलभ्यते। जलयंत भ्रमावेश सदृशीभिः प्रवृत्तिभिः सकलाः कलयन् सर्वाः कालाख्यां लभते विभुः इत्येषा कारिकापि अस्मिन् विषये अवश्यमेव अवलोकनीया भवति। अस्यां कारिकायां यत् प्रथम कांडे या कारिका अध्याहित कलामस्य कालशक्त्योपासिता इत्यत्र अध्याहित पदमस्ति, तत्सैव अध्याहित इति पदस्य विवरणम् अस्यां कारिकायाम् उपन्यस्तं। जलयंत भ्रमावेश सदृशीभिः यथा जलयंत्रं चलति तस्मिन् कश्चित् क्रमः अवलोक्यते, तेनैव क्रमेण सक्रमः सर्वथा अध्यस्तो भवति। एवमेव कालाख्ये तत्त्वे कालाख्ये सत्त्वे भ्रमावेशवशात् क्रियासन्निधान वशात् सर्वाः प्रवृत्तयः उपपन्ना भवन्ति। एवमेव सर्वप्रवृत्तिमन्तं प्रवृत्तिमतीं कालाख्यां शक्तिम् असो विभुः शब्दाख्यं ब्रह्म तत्र प्राप्नोति, तदैव सर्वं कार्यं करोति। एवमेव प्रकारेण तत् बहुधा विचाराः तत् उपपादिताः प्रकटीकृताः। एवमेव स्वयमेव विश्वात्मा एक एव परम ब्रह्म विधानम अवस्थाः तत्रापि या भेदाः परिलक्ष्यन्ते तेषामपि कारणं कालशक्तिरेव भवति। तेषामपि कारणं कालशक्तिरेव भवति। अतएव हेलाराजस्य इदं वाक्यं वयं स्वीकुर्मः। विश्वात्मा एक एव परं ब्रह्माभिधानम् सत्यो भावः सैव नानाविध कार्यकारितया अनंत शक्तित्वेन व्यवह्रियते। अत्र अनंत शक्तित्वेन इति कृते इदमेव ध्येयं यत् हेलाराजस्य वाक्यम् अनंत शक्तित्वेन अपरिमित शक्तित्वेन इति वाक्यं नोपन्यस्तम्, अनंत शक्तित्वेन इति वाक्यं पदमुपन्यस्तम्। अतः अविद्याख्या शक्ति यस्य बहुधा भेदाः असंख्य भेदाः वर्तन्ते ताः अनंत शक्तयः मध्यः या अनंत शक्तिमती सा मायाख्या शक्ति तत् सन्निधानं प्राप्नोति। तत्रैव कालशक्तेः सन्निवेशः। एतेन किं मया विवेचितं भवति?
ये वदन्ति केवलं कालाख्याशक्तिरेव अत्र मायाशक्ति नास्ति कालाख्याशक्तिरेव अस्ति ते चिन्त्याः भवन्ति। अत्र वस्तुस्तु मायाख्याशक्तिः भवति तस्याः मायाशक्तेरेव इयं घटकीभूता शक्ति कालाख्याशक्ति इति। तथा च क्रमिकाश्चक्रभ्रमिवत् परिवर्तमानं तत् प्रामुख्यं स्वातन्त्र्यं च कालशक्तेरेव अस्ति। अतः भ्रमिवत् परावर्तमानान् भावान् प्रकाशयन् कलयति भूतानि इति कालः इति। कालशब्दस्य व्युत्पत्तिरपि कलयति भूतानि इति कालः कथं यथा भ्रमिवत् परावर्तमानान् भावान् प्रकाशयति इति तत्र तस्य विवेचनं तत्। अतः स विभुः स्वतन्त्रः कालः विभुः स्वतन्त्रः परन्तु स्वातन्त्र्यं सापेक्षम्। अत्र इतत् न ध्येयं यत् कालाख्याशक्ति सर्वथा स्वतन्त्रशक्ति इति सिद्धान्तः नोपपद्यते। अन्ये तु एवं प्रतिपादयन्ति परन्तु अत्र गहन विवेचनेन एतत् न प्रतिभाति। पुनश्च न तत्त्वा तत्त्वयोर्भेदः इति वृद्धेभ्यः आगमः अतत्त्वमिति मन्यन्ते तत्त्वमेवाविचारितं विकल्परूपं भजते तत्त्वमेवाविकल्पितं न चार्थकालभेदेषु कालभेदश्च न चार्थकालभेदोऽस्ति कालभेदश्च गृह्यते। अस्यां कारिकायां यत् श्रीमता हेलाराजेन उपन्यस्तं तद्वयम् अवलोकयामः। यत् अत्र सत्यासत्ये द्वे रूपे स्तः। सत्यासत्ये द्वे रूपे स्तः। द्वैरूपता अस्य वास्तविकी नास्ति पारमार्थिकी नास्ति। परमार्थतः तस्य ब्रह्मणः किंवा कालाख्यः प्रभो कालाख्यस्य प्रभोः द्वयस्यापि पारमार्थिको भेदः नास्ति। तत्र योऽयं प्रकाशः सा विद्या अप्रकाशस्तु तमो अविद्या। विद्या विद्यायाः लक्षणमपि विद्यायाः प्रकाशरूपत्वम् अविद्यायाः तमरूपत्वं तत्र प्रतिभाति। प्रकाशाभावो प्रकाशो नाम कश्चित् प्रमाणसिद्धो निरूप्यः। किं नाम प्रकाशत्वं ततः कश्चित् प्रमाणसिद्धं किमप्रमाणसिद्धं तत्त्वमेव प्रकाशपदेन विधेयम्। एवं प्रकारेण प्रकाश विच्छेदः अविद्या परमार्थतो अविकल्पितं विकल्पनां विषयो तत्त्वं तदेव व्यवहार काले अन्यस्य भावात् विकल्पमानं विकल्प रूपं नानाविध भेदावभासमान सिद्धा सिद्ध अविद्यावशात् समोलम्बते। एवमेव प्रकारेण तत् स्पष्टं यावत् यावान् भेदः प्रभेदः अस्माभिः परिलक्ष्यते तत्सर्वम् अविद्यावशात्। अतः इदमेव कारणं भवति प्रभेद दर्शने अविद्यायाः। सा च विद्या स्वकीयया कालाख्या स्वतंत्र शक्त्या मूर्ति विवर्तन क्रिया विवर्तन इत्यादि प्रकारेण नानाविध विवर्तान् जनयति। मूर्ति विवर्त विषये यथा देश काला परिच्छन्ना काचित् सत्ता अयं सप्त अंगुल परिमितः दशांगुल घटः एतावान् घटः एतावान् महीयान् घटः इत्यादि कृत्वा सर्वं मूर्ति विवर्तः। अयं 10 वर्षीयः अयं 5 वर्षीयः इत्यादि कृत्वा क्रिया विवर्तः। एतद्देशीयः पूर्वदेशीयः
उत्तरदेशीयः इत्यादि क्रमः, देशक्रमः, कालक्रमः, इतः सर्वमेव क्रियावैचित्र्यरूपः कालक्रमः कालसत्याधारेण उत्पद्यते। एवं प्रकारेण मूर्तिवैचित्रतः, देशक्रमाभासवैचित्रतः सर्वत्रापि ये भेदाः परिलक्षिताः, ते भेदाः कालवशादेव परिलक्षिताः। परन्तु यत् जगतः प्रक्रिया वर्तते तत्र ब्रह्मणः विवर्तेव, ब्रह्मणः विवर्ते काचित् अविद्या एव कारणं भवति। सर्वत्रापि यावत् तया विद्या यथा वेदांत दर्शने आच्छादनादिकं पुनश्च यथा प्रक्रिया वर्तते तत्रापि तदेव अत्रापि सा विद्या सर्वम् आच्छादयति, कालशक्त्या क्रियां प्रकटयति। कालशक्त्या या कालशक्तेः क्रियायाः अत्यन्तं सन्निधानात् तद्वशमेवापन्नः तद्भावभावितः तद्यन्त्रारूढे आसक्तः स भ्रममिव आत्मनः नानाभावान् उपादेति। एवं प्रकारेण एव अस्याः कालशक्तेः महान् प्रभावः वर्तते। अन्ये आचार्याः कालस्य स्वातन्त्र्येण क्रियामन्तरा क्वचिदपि उपलब्धिः न जायते, अतः क्रियायामेव कालस्य सन्निवेशः अन्तर्भावः भवति इति प्रतिपादयन्ति। तत् विषये अहम् अन्यत् क्वचित् अवसरे प्रतिपादनं करिष्ये। इदानीम् इदमेव संक्षेपतः अहम् अवधारे यत् कालाख्याशक्ति स्वतन्त्राशक्ति स्वातन्त्र्यं सापेक्षं सर्वथा निरपेक्षं नास्ति। सर्वथा निरपेक्ष स्वातन्त्र्यं ब्रह्मणः एव तद्व्यक्तित्वं कस्यचिदपन्यस्यापि स्वातन्त्र्यं न भवति। एवमेव अन्यथा शब्दात् यो हि क्रिया सह तादात्म्यभावः तेन सह या विकारः जनितो भवति, अस्त्यादि भाव विकाराः संभवन्ति। तेभ्यः संरक्षणार्थम् अयमेव उपायः शब्दब्रह्मस्य शब्दब्रह्मणः मंत्रस्य वा मंत्रशक्तिर्वा अन्यासामपि विद्यानां शास्त्रादीनां च यो हि अभ्यासः सन्मार्ग परिवर्तनं चेत् जनैः कीते। अतः कालशक्तेः यत् यो हि क्रियात्मकः प्रभावः तेन सह रहितो भवति, तस्मात् स रहितो भवति। अतः तत् भावविकारः नोपपद्यते यथा सनकादीनाम् अन्येषां च महापुरुषाणां योगिनाम् अवस्था अतीव विशाला भवति। किं साधनया ते कालशक्तेः प्रभावं दूरं कुर्वन्ति। अतः वयमपि एवं भूतेषु मार्गेषु प्रवृत्ताः भवामः इति कृत्वा अहमद्य एतावदैव उक्त्वा स्वकीयं वाचम् अवसायामि। सर्वेभ्यः प्रणामान् करोमि। प्रणामः। नमस्कारः।